दिनेशः तस्य नाम रमेशः तस्य नाम रमेशः
Yeah.
Thank you.
के अकार अकार अंत एवं भाव अकार इत्युक्ते अकार मतलब अंत इत्युक्ते लास्ट यस्य अंते लक्ष्म्या एवं
विष्णु पुनः सरस्वत्याः पतिः ब्रह्मदेवः पुनः एक संख्या पार्वती पार्वत्याः पतिः शिवः गौर्याः पतिः शिवः Thank you.
ఆశ్రమ ముఖ్య అస్తి ఋషి
제가 한번 마음 갈등하게 전에 오늘 음식으로 와 하나 무사가 한번 따님 차로 오는 그런 거 아예 제가 아직 하나 무사가 한번 영배니가 만들어 드리자 보라.
द्विपञ्चाशत् 52 पत्रिकाः आगच्छन्ति त्रिमासे एकमासे पञ्चदिवसीय पाक्षिकं साप्ताहिकं बहवः सन्ति इदानीम् अहम् एकं दर्शनाय आगत्वा पुनः एकं पुस्तकम् आगच्छति चन्दमामा पुस्तकम् एतदपि पठनमेव आगच्छति चेदीता अस्ति तत् पुस्तकप्रकाशनं भवति चेदीता अत्र भिन्नभिन्नवार्ताः आगच्छन्ति बालकानां कृते अत्र यथाचित् वाचकानां वयं लघुलघुकथा भवति मम स्मृतयः मेरियाति इति महोदय पुनः